एम आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका ऋचा झा। आदौ मुख्य वार्ताः। विपक्षी सत्तारूढ़ सदस्यैः क्रियमाणेन कोलाहलेन लोकसभायाः राज्यसभायाः च कार्याचरणं पूर्ण दिवसं यावत् स्थगितं जातम्। राष्ट्रपति पदासीना द्रौपदी मुर्मू श्वारभ्य असमराज्यस्य त्रिदिवसीय यात्रायां वर्तते। यात्रावधौ विविध कार्यक्रमेष् च भागं भजिष्यति। स्टैंड अप इंडिया योजनान्तर्गतं 80,000+ अधिकाभ्यः महिलोद्यमिभ्यः 640,000+ अधिकानां रूप्यकाणां ऋणम् अभिस्वीकृतम्। अमेरिकया प्रोक्तं यत् तेन अरुणाचल प्रदेशः भारतस्याभिन्नाङ्गत्वेन स्वीक्रियते। सहैव तेन अरुणाचल प्रदेशस्य केषाञ्चित क्षेत्राणां परिवर्तित नामानि विरुध्य चीनस्य निन्दा कृता। अपि च क्रीडा वार्तासु इण्डियन प्रीमियर लीग 20-20 क्रिकेट प्रतिस्पर्धायाम् अद्य गुवाहाट्याः बासापाडा क्रिकेट क्रीडांगणे सायं 7:30 राजस्थान रॉयल्स दलं पंजाब किंग्स दलं सम्मुखीकरिष्यति। अथ वार्ताः विस्तरेण। वित्त संकल्पना सत्रस्य द्वितीये चरणे निरन्तरम् अद्य 14 दिवसे अपि संसदि गतिरोधः यथावत् आसीत्। विपक्षी सत्तारूढ़ सदस्यैः क्रियमाणे कोलाहलमध्ये लोकसभायाः राज्यसभायाः च कार्याचरणं पूर्ण दिवसं यावत् स्थगितं जातम्। विपक्षी दलानां सदस्याः अडाणी समूह प्रकरणं विरुध्य संयुक्त संसदीय समितिं स्थापयितुं याचन्ति स्म। सममेव सत्तारूढ़ दलस्य सदस्याः कांग्रेस दलस्य नेता राहुल गांधी इत्येतं भारतीय लोकतंत्रोपरि कृतां टिप्पणीमालक्ष्य क्षमां याचितुं प्रार्थितवन्तः। लोकसभायामद्य सदन कार्याचरणस्य समारब्धे एव कांग्रेस डीएमके दलयोः सांसदाः मध्ये सदनम् एकत्रीभूय संयुक्त संसदीय समित्या अन्वीक्षणं कारयितुं याचितवन्तः। अपरत्र राज्यसभायामपि सदन कार्याचरणस्य समारब्धे एव कांग्रेस सदस्यैः संयुक्त संसदीय समित्या अदानी प्रकरणं विरुध्य अन्वीक्षण कार्यं याचितम्। आम आदमी पार्टी वामपंथी दल डीएमके तृणमूल कांग्रेस चेत्यादीनि दलानि समेत्य अन्ये सदस्याः स्वकीय स्थानेषु उत्थितवन्तः। अनन्तरं आम आदमी पार्टी कांग्रेस दलयोः सदस्याः मध्ये सदनम् एकत्रिताः जाताः। सत्तारूढ दलस्य सदस्याः राहुल गांधीं विरुध्य उच्चैर्घोषं कृतवन्तः, येन सभापतिः जगदीप धनकड़ः सदन कार्याचरणं पूर्ण दिवसं यावत् स्थगितवान्। राष्ट्रपति पदासीना द्रौपदी मुर्मू श्वारभ्य त्रिदिवसीय यात्रायाम् असम राज्यं प्रयाति, यत्र सा विविध कार्यक्रमेष् भागं भजिष्यति। मुर्मू वर्या श्वः पूर्वं काजीरंगा राष्ट्रियोद्यानं गमिष्यति, यत्र सा जीप यानेन भ्रमणं विधाय भारते गजानां संरक्षण विषये समायोजितां प्रदर्शिनीम् उद्घाटयिष्यति। यात्रायाः द्वितीये दिवसे सा काजीरंगा राष्ट्रियोद्याने गजोत्सवः अस्य वर्षस्य उद्घाटनमपि करिष्यति। अवधेयं यत् गजपरियोजनायाः 30 वर्षपूर्त्यवसरे एषः उत्सवः आयोज्यते। अस्योत्सवस्य आयोजनं केन्द्रीय पर्यावरण वन विभाग राज्य प्रशासन चेत्यादीनां संयुक्त तत्वावधाने क्रियते। असमस्य मुख्यमंत्री हेमंत बिस्व शर्मा, केन्द्रीय पर्यावरण अथ वन मंत्री भूपेन्द्र यादव चापि अस्मिन् अवसरे उपस्थास्यतः। तस्मिन्नेव दिने मुर्मूवर्या गुवाहाटी उच्च न्यायालयस्य प्लैटिनम जयंती समारोहे सम्मिलिता भविष्यति। राष्ट्रपति पदासीना द्रौपदी मुर्मू अद्य राष्ट्रपति भवने अस्य वर्षस्य द्वितीये नागरिकालंकरण समारोहे पद्म पुरस्कारान् प्रदास्यति। राष्ट्रपति इतः प्राक् नागरिकालंकरण समारोहे मार्च मासस्य 22 दिनांके 3 पद्मविभूषण 4 पद्मभूषण 47 पद्मश्री इत्येताः पुरस्काराः प्रदत्तवती। एताः पुरस्काराः उपराष्ट्रपतेः जगदीप धनखड़स्य, प्रधानमन्त्रिणः नरेन्द्र मोदिनः, लोकसभाध्यक्षस्य ओम बिरला इत्येतस्य, गृहमन्त्रिणः अमित शाहस्य, सूचना प्रसारण मन्त्रिणः अनुराग सिंह ठाकुरस्य अथ च अन्य गणमान्य जनानां उपस्थितौ प्रदत्ताः आसन्। अवधेयं यत् देशे पद्म विभूषण पद्मश्री चेत्यादयः पद्म पुरस्काराः
कला सामाजिक कार्य जनसेवा विज्ञान अभियांत्रिकी व्यापारोद्योग औषध साहित्य शिक्षा खेल प्राशासनिक सेवा सदृशेभ्यः विभिन्न क्षेत्रेभ्यः प्रदास्यन्ते। संस्कृत वार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जाल पटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रशासनेन स्टैंड अप इंडिया योजनान्तर्गतं 80,000+ अधिकाभ्यः महिलोद्यमिभ्यः 640,000+ अधिकानां रूप्यकाणां ऋणम् अभिस्वीकृतम्। स्टैंड अप इंडिया योजनायाः सप्तम वर्ष ग्रन्थ्यवसरे केन्द्रीय वित्तमंत्री निर्मला सीतारमण प्रोक्तवती यत् अयं गर्वस्य संतोषस्य च विषयः अस्ति यत् बहुसंख्याकाभिः महिलाभिः अनुसूचित जाति जनजात्योद्यमिभिः ऋणानि प्राप्तानि। ध्यानास्पदं वर्तते यत् स्टैंड अप इंडिया योजना 16-20 शततमाब्दे अप्रैल मासस्य पंचम दिनांके समारब्धा, यस्याः लक्ष्यं महिलासु अनुसूचित जाति जनजाति सदस्येषु च उद्यमशीलतायाः प्रोत्साहनं करणीयमस्ति। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य उक्तं यत् अनुसूचित जाति जनजाति इत्येतयोः समुदाययोः सशक्तीकरणम् अथ महिला सशक्तीकरणं च सुनिश्चेतुं स्टैंड अप इंडिया इत्येतस्य उपक्रमस्य महती भूमिका अस्ति। प्रधानमन्त्रिणा एकस्मिन् ट्वीट संदेश माध्यमेन कथितं यत् अद्य भारतेन स्टैंड अप इंडिया इत्युपक्रमस्य 7 वर्षाणि पूरितानि, अस्योपक्रमस्य भूमिका च स्वीकृता। अमेरिकया अरुणाचल प्रदेशे केषांचित् स्थानां नामानि परिवर्तयितुं चीनस्य कुप्रयासः निन्दितः। एकस्य प्रश्नस्योत्तरे व्हाइट हाउस इत्यस्य वार्ता सचिवः कैरिन जीन पियरे इत्यसौ प्रावोचत् यत् अमेरिका अरुणाचल प्रदेशं भारतस्य भिन्नंगत्वेन स्वीकरोति। चीनस्य नागरिक प्रकरण मन्त्रालयेन अरुणाचल प्रदेशे 11 स्थानानां नामानि परिवर्तितानि, यस्यानन्तरं अमेरिका एतद् वक्तव्यम् अयच्छत्। इतः पूर्व विदेश मन्त्रालयस्य आधिकारिक प्रवक्ता अरिन्दम बागची इत्यनेन प्रोक्तमासीत् यत् नैषः प्रथमावसरः यदा चीनः एतादृशं प्रयासं विहितवान्। सहैव तेन प्रोक्तं यत् भारतं चीनेन कृतं कुकृत्यं विरुध्य स्वकीयापत्तिं प्रकटीकृतवत्। श्री बागची सबलं प्रोक्तवान् यत् अरुणाचल प्रदेशः भारतस्याभिन्नम् अविभाज्यं च अंगमस्ति, अपि च केषांचित् स्थानानां नाम परिवर्तनेन अस्य वास्तविक स्वरूपं न परिवर्तनं यास्यति। दक्षिण सूडानस्य एकं संसदीय शिष्टमण्डलम् अद्य राष्ट्रपति भवने राष्ट्रपतिं द्रौपदी मुर्मुं मेलितवत्। अस्य शिष्टमण्डलस्य नेतृत्वं दक्षिण सूडानस्य राष्ट्रिय सभाध्यक्षः जेम्मा नूनू कम्बा इत्येषः कृतवान्। मुर्मू वर्या शिष्टमण्डलस्य स्वागतं कुर्वन्ती अवदत् यत् भारत दक्षिण सूडानयोः मध्ये सौहार्द मैत्रीपूर्ण सम्बन्धाः सन्ति। राष्ट्रपति पदासीनया द्रौपदी मुर्मू वर्यया विश्वासः प्रकटितः यत् दक्षिण सूडानस्य युवकाः भारतीय प्रौद्योगिकी शैक्षिक सहयोगस्य अथ भारतीय सांस्कृतिक सम्बन्ध परिषदः च प्रशिक्षणस्य सहैव एतैः संस्थानैः प्रदत्त कार्यक्षमता निर्माण विषयकानां छात्रवृत्ति सम्बन्ध कार्यक्रमाणाम् अवसरान् लप्स्यन्ति। भारतस्य G20 इत्येतस्य अध्यक्षतान्तर्गतस्य द्वितीयाजीविका कार्यसमूहोपवेशनम् अद्य गुवाहाट्यां सम्पन्नम्। श्रमाजीविका मन्त्रालयस्य संयुक्त सचिवः रूपेश कुमार ठाकुरः वार्ताहरान् संसूचितवान् यत् सर्वेऽपि सदस्य देशाः अधिकांश मन्त्रिस्तरीय घोषणासु सहमतिं प्रदत्तवन्तः। तत्रैव केषुचित् शेष विषयेष् जिनेवा नगरे चर्चा भविष्यति। इंडियन प्रीमियर लीग 20-20 क्रिकेट प्रतिस्पर्धायाम् अद्य गुवाहाट्या बासापाडे क्रिकेट क्रीडांगणे सायं 7:30 राजस्थान रॉयल्स दलं पंजाब किंग्स दलं सम्मुखीकरिष्यति। ह्यः रात्रौ दिल्ल्याः अरुण जेटली क्रीडांगणे गुजरात टाइटन्स दलेन दिल्ली कैपिटल्स दलं 6-0 पराजितम्। ध्यातव्यमिदं यत् अस्यां क्रिकेट प्रतिस्पर्धायां गुजरात टाइटन्स दलेन अनारतं द्वितीय वारं विजयम् अधिगतम्। इति वार्ताः।